इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। जम्मू कश्मीर हरियाणा राज्ययोः विधानसभा निर्वाचनाय प्रचाराभियानं सजवं प्रवर्तते। वाणिज्य उद्योग मंत्रालयेन उक्तं यत् उपभोक्तृभ्यः समुचित मूल्ये पलाण्डोः उपलब्धतां सुनिश्चेतुं प्रशासनं नूतन रणनीतिं स्वीकुर्वत् अस्ति। 2024-तमवर्षस्य इफ्फी इत्यसमवायेन बेस्ट डेब्यू इंडियन फिल्म सेक्शन अर्थात् सर्वश्रेष्ठ पदार्पण भारतीय चलचित्र अनुभागः इति नामकः नूतनः प्रभागः प्रारब्धः। अपि च 45तमं फिडे शतरंज ओलंपियाड प्रतिस्पर्धायां भारतस्य महिला शतरंज दलेन हंगरी देशे स्विट्जरलैंड दलं 3-1 इति अंक अंतरालेन पराजितम्। अथ वार्ताः विस्तरेण। जम्मू कश्मीर हरियाणा राज्ययोः विधानसभा निर्वाचनाय प्रचाराभियानं सजवं प्रवर्तते। प्रधानमंत्री नरेंद्र मोदी अद्य जम्मू कश्मीरस्य डोडा क्षेत्रे एकां नैर्वाचनिक जनसभां सम्बोधितवान्। तत्र असौ विपक्षिदलानि आलोचयन् प्रोक्तवान् यत् जम्मू कश्मीरोऽयम् अधुना विकासस्य नवीनां गाथां लिखति। श्रीमोदी अवदत् यत् निर्वाचनमिदं जम्मू कश्मीरस्य भाग्यं निर्धारणं करिष्यति, सममेव एकस्य सुरक्षितक्षेत्रस्य अपि निर्माणं करिष्यति। जम्मू कश्मीरे विधानसभा निर्वाचनस्य प्रथमचरणाय 24 विधानसभासनेभ्यः मतदानम् अस्य मासस्य 18 दिनाङ्के भविष्यति। अस्मिन्नेव क्रमे हरियाणा प्रदेशे एकस्मिन्नेव चरणे विधानसभा निर्वाचनाय प्रचाराभियानं सजवं प्रवर्तते। अस्मिन् प्रदेशे 90 आसनेषु विधानसभा निर्वाचनाय मतदानम् अक्टोबर मासस्य 5 दिनाङ्के भविष्यति। वाणिज्य उद्योग मंत्रालयेन उक्तं यत् उपभोक्तृभ्यः समुचित मूल्ये पलाण्डोः उपलब्धतां सुनिश्चेतुं प्रशासनं नूतनं रणनीतिं स्वीकुर्वत् अस्ति। वर्धमानानाम् आवश्यकता आपूर्ति स्थितीनां मूल्यप्रवृत्तीनां च आधारेण पलाण्डोः लक्षितां स्थिरां च आपूर्तिं सुनिश्चेतुं राज्यसर्वकारैः सह सम्मिल्य कार्यं क्रियते। अस्य मासस्य 5 दिनाङ्के मोबाइल वैन इत्यत्र 35 रूप्यकाणां प्रति किलोग्राम मितेन उचित मूल्येन पलाण्डोः विक्रयः आरब्धः। दिल्ली, मुम्बई, चेन्नई चेति नगरेषु विक्रयः आरब्धः। आगामिषु दिनेषु हैदराबाद, बेंगलुरु, कोलकाता इत्यादि नगराणि समेत्य सर्वेषु राज्यराजधानी क्षेत्रेषु अपि पलाण्डोः विक्रयणं विस्तारितं भविष्यति। युव चलचित्र निर्मातॄणां कृते 2024-तमवर्षस्य भारतीय अंताराष्ट्रीय चलचित्र महोत्सव इत्यनेन बेस्ट डेब्यू इंडियन फिल्म सेक्शन अर्थात् सर्वश्रेष्ठ पदार्पण भारतीय चलचित्र अनुभागः इति नामकः नूतनः प्रभागः प्रारब्धः। 55तमः इफ्फी गोवा नगरे नवंबर मासस्य 20 दिनाङ्कतः 28 दिनाङ्कपर्यन्तं प्रचलिष्यति। अनेन प्रभागमाध्यमेन इफ्फी देशस्य विभिन्नानि आख्यानानि चलचित्रशैलीनां च प्रदर्शयन्तः भारतीयपदार्पणचलचित्रेषु अपि केन्द्रीभवति। एतानि चयनानि यूनां चलचित्रनिर्मातॄणां रचनात्मकदृष्टिम्, अद्वितीयकथाकथनपद्धतिं च प्रकाशयिष्यन्ति, नूतनप्रतिभां मञ्चं च प्रदास्यन्ति, उदयमान निर्देशकानां कार्यं च प्रदर्शयिष्यन्ति। सर्वोत्तम पदार्पण भारतीय चलचित्र विभागे सर्वोत्तमानि 5 प्रथमं चलचित्राणि चित्वा तेषां प्रदर्शनं च भविष्यति। बेस्ट डेब्यू इंडियन फिल्म सेक्शन इत्यस्य प्रविष्टयः अधुना उद्घाटिताः सन्ति। समापनतिथिः सितंबर मासस्य 23 अस्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तंत्रांशे अपि उपलब्धो भविष्यति। प्रधानमंत्री नरेंद्र मोदी गुजरातस्य देहगाम क्षेत्रे निमज्जितानां जनानां मृत्योः सन्दर्भे दुःखं प्रकटितवान्। श्रीमोदिना पीडितानां कृते अनुग्रहराशेः अपि घोषणा कृता। एकस्मिन् सामाजिकान्तर्जालीय पटले प्रधानमन्त्रिणा समुदीरितं यत् प्रधानमन्त्री राष्ट्रिय आपदोद्धार कोषात् प्रत्येकस्य मृतकस्य परिजनेभ्यः 2 लाख रूप्यकाणाम् अनुग्रहराशि प्रदास्यते। व्रणितेभ्यः 50,000 रूप्यकाणि प्रदास्यते।
अद्य प्रातः उत्तरी कश्मीरस्य बारामुला जनपदस्य क्रेरी क्षेत्रे संघर्षविरामोल्लङ्घने 3 आतङ्कवादिनः मारिताः। आरक्षिबलानुसारं क्रेरी क्षेत्रस्य चाक-ए-तपर इत्यत्र सुरक्षाबलैः साकम् आतङ्कवादिनां मध्ये संघर्षावधौ आतङ्कवादिनः मृत्युमुपगताः। मृतकानाम् आतङ्कवादिनां सम्प्रति अभिज्ञानान्वेषणकार्यं प्रचलति। कांग्रेस दलस्य अध्यक्षः मल्लिकार्जुन खड़गे हरियाणायाम् आगामि विधानसभा निर्वाचनाय अद्य दलस्य त्रिवरिष्ठनेतृन् एआईसीसी वरिष्ठ पर्यवेक्षकत्वेन नियुक्तवान्। ते च सन्ति अशोक गहलोतः, अजय माकनः, प्रताप सिंहश्च। भारतीय ऋतुविज्ञान विभागेन अद्य पश्चिमबंगालस्य गंगायाः तटीक्षेत्रेषु अद्य ओडिशा झारखण्डेव अतिवृष्टेः अनुमानं कृतम्। आगामि 2 दिवसं यावत् छत्तीसगढ़े पूर्वीय मध्यप्रदेशे च अतिवृष्टेः सम्भावना वर्तते। ऋतुविज्ञान विभागेन अग्रिमेषु 48 होरासु अरुणाचल प्रदेश, उपहिमालय, पश्चिम बंगाल, सिक्किम, बिहार, उत्तर प्रदेश, नागालैंड, मणिपुर, मिजोरम, त्रिपुरा, असम, मेघालय प्रदेशे च अतिवृष्टिः अनुमानित। प्रधानमंत्री नरेंद्र मोदी, गृहमंत्री अमित शाह, रक्षामंत्री राजनाथ सिंह च हिंदी दिवस्य अवसरे देशवासिनां कृते शुभकामनाः प्रदत्तवन्तः। श्री मोदी हिंदी भाषायाः महत्त्वस्य विषये एकं दृश्यश्रव्यलघुचलच्चित्रसन्देशम् अन्तर्जालीय माध्यमेन प्रख्यापितवान्। गृहमंत्री अमित शाह स्वसन्देशे उक्तवान् यत् राजभाषा विभागः शीघ्रमेव 8मी सूच्यां समाविष्टानां सर्वासु भाषासु हिंदी भाषायाः अनुवादार्थम् एकम् अन्तर्जालीय तन्त्रांशं प्रारभते। अनेन अत्यल्पे काले आर्टिफिशियल् इंटेलिजेंस इत्यस्य माध्यमेन सर्वासु भाषासु पत्राणि, भाषणानि च अनुवादिताः भविष्यन्ति। रक्षामंत्री राजनाथ सिंह अपि देशे विदेशे च हिंदी भाषायाः राजभाषारूपेण स्वीकरणस्य महत्त्वस्य विषये एकं दृश्यश्रव्यमाध्यमेन लघुसन्देशं प्रख्यापितवान्। अस्मिन् अवसरे केन्द्रीय गृहमंत्री अमित शाह अवदत् यत् देशस्य एकतायै हिंदी भाषायाः अद्वितीया भूमिका अस्ति। असौ अवदत् यत् हिंदी भाषायाम् अपि च अन्यभाषासु स्पर्धा नास्ति। अद्य नवदिल्ल्यां राजभाषा हीरक जयन्ती उत्सवे 4थस्य अखिल भारतीय राजभाषा सम्मेलनस्य उद्घाटनसत्रे च सम्बोधयन् श्री शाह अवदत् यत् सर्वासु भाषासु सुदृढीकरणेन एव सशक्तं राष्ट्रं निर्मातुं शक्यते। सः अवदत् यत् राष्ट्रीय शिक्षानीतौ बालकाः स्वमातृभाषायां शिक्षां प्राप्नुयुः इति सुनिश्चित्य विशेषं बलं दत्तम् अस्ति। केन्द्रीय प्रशासनेन एकं महत्त्वपूर्णं पदक्षेपो विहितः यत्र बासमती व्रीहे निर्यातम् इतोपि वर्धनाय निर्यातस्य न्यूनतमं शुल्कम् अपाकरणस्य निर्णयो विहितः। पदक्षेपोऽयं व्यापारस्य चिन्ताः व्रीहे च पर्याप्त गृहोत्पादक उपलब्धता सुनिश्चितं करिष्यति। झारखण्डे करमपर्व अशेषैः राज्ये धार्मिकोत्साहेन हर्षेण च आमान्यते। पर्वमिदं झारखण्डस्य सर्वाधिक लोकप्रिय उत्सवेषु अन्यतमं वर्तते। इदं पर्व सस्येन सह सम्बन्धितः अस्ति। सममेव करम वृक्षं प्रति श्रद्धाञ्जलित्वेन कार्यं करोति। वृक्षोऽयम् उर्वरता, समृद्धि, शुभस्य च प्रतीकम् अस्ति। आंध्र प्रदेशे केन्द्रीय नागरिक उड्डयन मंत्री के राममोहन नायडू अद्य विजयवाड़ायाः गन्नवरम विमानस्थानके परियोजनानाम् उद्घाटनम् अकरोत्। यस्योद्देश्यं क्षेत्रस्य विमानन्मूलसंरचनायाः वर्धनं वर्तते। विजयवाड़ा विमानस्थानकाय नूतनमार्गस्य उद्घाटनम् अकरोत्, येन यात्रिणां प्रापणे उल्लेखनीय परिष्कारस्य विश्वासो वर्तते। श्री नायडूवर्येण विजयवाड़ा अथ च नई दिल्ली मध्ये एका नूतन इंडिगो उड्डयन सेवा अपि आरब्धा, येन राष्ट्रीय राजधान्याः सह विमानसम्पर्कः वर्धितः। कृषि राज्यमंत्री रामनाथ ठाकुर उक्तवान् यत् भारतं खाद्यसुरक्षां पोषणं च विधाय विश्वस्य बृहत्तमं खाद्याधारितं सुरक्षा कार्यक्रमं कार्यान्वितं करोति। अद्य ब्राजीलस्य क्यूबा नगरे G20 समवायस्य कृषिमन्त्रिणाम् उपवेशने श्री ठाकुर अवदत् यत् प्रधानमन्त्री श्री नरेन्द्र मोदी इत्यस्य नेतृत्वे भारतं कृषिविकासाय प्राधान्यं ददाति। सः अवदत् यत् भारतस्य दृष्टिः न केवलं उत्पादकतायाम् अपितु आर्थिक सामाजिक पर्यावरण स्थायित्वं सुनिश्चेतुं, कृषकाणां समृद्धिं वर्धयितुं, विकासस्य व्यापक दृष्टिकोणं च केन्द्रीकर्तुं वर्तते इति वार्ताः।